ततो युद्ध परिश्रांतं समरे चिंतयास्थितं रावणंचाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतोरणम् उपागम्या ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगृह्यं सनातनम् येन सर्वान् अरीन्वत्सा समरे विजीष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपाप प्रणाशनम् चिन्ताशोक प्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्ध प्रजापतिः महेन्द्रो धनदक्कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः सात्याह्यस्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः ककःपूषा गभस्तिमान् सुवर्ण सदृशो भानुः हिरण्यरेता दिवाकरः हरिदस्वः सहस्राच्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मदनस्यम्भुस्पष्टामार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भो दितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाधस्तमो बेधी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीदी प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रमोदाय मार्ताण्डाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय अमितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय ऋचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभु पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्तिभूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैव अग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीतटिराघव पूजयस्वै नमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजीष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजानस्तशोको भवत्तदा धारयामास तु प्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षम् अवाप्तवान् त्रिराचं यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महतामधेतस्य ध्रुवोऽभवत् अधिरवरवदन्निरीक्ष रामं मुदितमनाः परमं प्रहृष्यमाणः निशचरपतिसङ्ख्ययं विदित्वा सुरगणमध्यगचो वचस्त्वरेति।